योरावृणी महे गातुं यज्ञया गातुं यज्ञपतये दैवी स्वस्ति रस्तु नः स्वस्ति मानुषेभ्यः ऊर्ध्वं जि गातु सिन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 सहस्रशीरिषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अच्छतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येसानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागुं च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वबुधयत् पुरुषः पादोऽस्येहाभावात्पुनः ततो विश्वं व्यक्रामत् शासनानसनेऽपि तस्माद्विराडजायत विराजोऽधिपूरुषः सजातोऽत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा यज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धविः सप्तास्यासन्परिधयः त्रिः सप्त समिधकृताः देवा तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वभुतः सम्भृतम् पृषदाज्यम् पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान्ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः जज्ञिरे छन्दागुंसि जज्ञरेतस्मात् यजुस्तस्मादजायत तस्माद स्वा भयादतः गावोह चोभयादतः तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ का कावूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्योऽजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णौ जौ समवर्तत पद्भ्यां भूमिर्दिश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतम् पुरुष आदिच्य वर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहारा शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृतैह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देह नाकं महिमानः यत्र पूर्वे सन्ति देवाः भूतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतैह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा ॐ तत्संयोरावृणीमहे गातुं यज्ञाया गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ओं जिगातु केषजं सिन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ चान्ति शान्ति शान्तिः